ज्ञानशक्तिमुमां दृष्ट्वा यद्दृष्टं योम्नि शम्भुना यच्चोक्तं ब्रह्मणा पूर्वं शरीरं तु शरीरिणाम् यच्चापि हसितं तेन देवेन परमेष्टिना एतत्कार्यचतुष्केण पृथिव्यां च चतुष्वपि प्रदीप्तास्यो महादीपः कुमारो भसयिन्दिशः परमेष्टिगुणैर्युक्ता साक्षात् रुद्र इवापरः उत्पन्नमात्रो देवानां योषितः सम्प्रमोहयन् कान्त्या दीप्त्या तथा मूर्त्या रूपेण च महात्मवान् तद्दृष्ट्वा परमं रूपं कुमारस्य महात्मनः उमानिमीशनेत्राभ्यां तमपश्यति भामिनी श्रीपरमेश्वर उवाच विनायको विघ्नकरो गजास्यो गणेशनामा च भवस्य पुत्रः एते च सर्वे तव यान्तु भृत्या विनायकाः क्रूरदृशः प्रचण्डाः उच्छुष्मदानादिविवृद्धदेहः कार्येषु सिद्धं प्रतिपादयन्तः भवाञ्च देवेषु तथा मुख्येषु कार्येषु चान्येषु महानुभावात् अग्रेषु पूजां लभतेऽन्यथा च विनाशयिष्यस्य कार्यसिद्धिम् इत्येवमुक्त्वा परमेश्वरेण सुरैः समौ काञ्चन कुम्भसंस्थैः जलैस्तदा सावभिषिक्तगात्रो रराज राजेन्द्रविनायकानां दृष्ट्वाभिषिच्यमानं तु देवास्तं गणनायकं तुष्टुवुः प्रयताः सर्वे त्रिशूलस्त्रस्य सन्निधौ त्रिशूलास्त्रस्य सन्निधौ नमस्ते गजवक्त्राय नमस्ते गणनायक विनायक नमस्तेस्तु नमस्ते चण्डविक्रमा नमस्तेस्तु विघ्नकर्त्रे नमस्ते सर्पमेखला नमस्ते रुद्रवक्त्रोद्धा प्रलम्बजठराश्रिता सर्वदेव नमस्काराद विघ्नं कुरु सर्वदा विघ्नं कुरु सर्वदा। श्रीपार्वत्युवाच अपुत्रोऽपि लभते पुत्रा न धनोऽपि धनं लभेत् यं यमिच्छेत् मनसा तं लभति मानवः एवं स्तुतस्तदा देवैः महता गणनायकः अभिषिक्तस्य रुद्रस्य सोमस्यापच्यतां गतः एतस्यां यस्तिलान् भुक्त्वा भक्त्या गणपतिं नृपा आराधयति तस्यासु तुष्यते नास्ति संशयः आराधयति तस्यासु तुष्यते नास्ति संशयः यश्चैतत्पठे स्तोत्रं यच्चैतत् शृणुयात् सदा
न तस्य विघ्ना जायन्ते न पापं सर्वदा नृप। ज्ञानशक्तिमुमां दृष्ट्वा यद्दृष्टं योऽम्निशम्भुना यच्चोक्तं ब्रह्मणा पूर्वं शरीरं तु शरीरिणां यच्चापि हसितं तेन देवेन परमेष्टिना एतत्कार्यचतुष्केण पृथिव्यां च चतुष्वपि प्रदीप्तास्यो महादीपः कुमारो भस इन्दिशः परमेष्टिगुणैर्युक्ता साक्षात् रुद्र इवापरः उत्पन्नमात्रो देवानां योषितः सम्प्रमोहयन् कान्त्या दीप्त्या तथा मूर्त्या रूपेण च महात्मवान् तद्दृष्ट्वा परमं रूपं कुमारस्य महात्मनः उमानिमीशनेत्राभ्यां तमपश्यति भामिनी। श्रीपरमेश्वर उवाच विनायको विघ्नकरो गजास्यो गणेशनामा च भवस्य पुत्रः एते च सर्वे तव यान्तु भृत्या विनायकाः क्रूरदृशः प्रचण्डाः उच्छुष्मदानादिविवृद्धदेहः कार्येषु सिद्धं प्रतिपादयन्तः भवाञ्च देवेषु तथा मुख्येषु कार्येषु चान्येषु महानुभावात् अग्रेषु पूजां लभतेऽन्यथा च विनाशयिष्यस्य कार्यसिद्धिम् इत्येवमुक्त्वा परमेश्वरेण सुरैः समौ काञ्चन कुम्भसंस्थैः जलैस्तदा सावभिषिक्तगात्रो रराज राजेन्द्र विनायकानां दृष्ट्वाभिषिच्यमानं तु देवास्तं गणनायकौ तुष्टुवुः प्रयताः सर्वे त्रिशूलस्त्रस्य सन्निधौ त्रिशूलास्त्रस्य सन्निधौ। नमस्ते गजवक्त्राय नमस्ते गणनायक विनायक नमस्तेस्तु नमस्ते चण्डविक्रमा नमस्तेस्तु विघ्नकर्त्रे नमस्ते सर्पमेखला नमस्ते रुद्रवक्त्रोद्धा प्रलम्बजठराश्रिता सर्वदेव नमस्काराद विघ्नं कुरु सर्वदा विघ्नं कुरु सर्वदा। श्रीपार्वत्युवाच अपुत्रोऽपि लभते पुत्रा न धनोऽपि धनं लभेत् यं यमिच्छेत् मनसा तं लभति मानवः एवं स्तुतस्तदा देवैः महता गणनायकः अभिषिक्तस्य रुद्रस्य सोमस्यापच्यतां गतः एतस्यां यस्तिलान् भुक्त्वा भक्त्या गणपतिं नृपा आराधयति तस्याशु तुष्यते नास्ति संशयः
आराधयति तस्यासु तुष्यते नास्ति संशयः। यश्चैतत्पठे स्तोत्रं यच्चैतच्छृणुयात् सदा न तस्य विघ्ना जायन्ते न पापं सर्वदा नृप। ज्ञानशक्तिमुमां दृष्ट्वा यद्दृष्टं योऽम्निशम्भुना यच्चोक्तं ब्रह्मणा पूर्वं शरीरं तु शरीरिणां यच्चापि हसितं तेन देवेन परमेष्टिना एतत्कार्यचतुष्केण पृथिव्यां च चतुष्वपि प्रदीप्तास्यो महादीपः कुमारो भस इन्दिशः परमेष्टिगुणैर्युक्ता साक्षात् रुद्र इवापरः उत्पन्नमात्रो देवानां योषितः सम्प्रमोहयन् कान्त्या दीप्त्या तथा मूर्त्या रूपेण च महात्मवान् तद्दृष्ट्वा परमं रूपं कुमारस्य महात्मनः उमानिमीशनेत्राभ्यां तमपश्यति भामिनी। श्रीपरमेश्वर उवाच विनायको विघ्नकरो गजास्यो गणेशनामा च भवस्य पुत्रः एते च सर्वे तव यान्तु भृत्या विनायकाः क्रूरदृशः प्रचण्डाः उच्छुष्मदानादिविवृद्धदेहः कार्येषु सिद्धं प्रतिपादयन्तः भवाञ्च देवेषु तथा मुख्येषु कार्येषु चान्येषु महानुभावात् अग्रेषु पूजां लभतेऽन्यथा च विनाशयिष्यस्य कार्यसिद्धिम् इत्येवमुक्त्वा परमेश्वरेण सुरैः समौ काञ्चन कुम्भसंस्थैः जलैस्तदा सावभिषिक्तगात्रो रराज राजेन्द्र विनायकानां दृष्ट्वाभिषिच्यमानं तु देवास्तं गणनायकौ तुष्टुवुः प्रयताः सर्वे त्रिशूलस्त्रस्य सन्निधौ त्रिशूलास्त्रस्य सन्निधौ। नमस्ते गजवक्त्राय नमस्ते गणनायक विनायक नमस्तेस्तु नमस्ते चण्डविक्रमा नमस्तेस्तु विघ्नकर्त्रे नमस्ते सर्पमेखला नमस्ते रुद्रवक्त्रोद्धा प्रलम्बजठराश्रिता सर्वदेव नमस्काराद विघ्नं कुरु सर्वदा विघ्नं कुरु सर्वदा। श्रीपार्वत्युवाच अपुत्रोऽपि लभते पुत्रा न धनोऽपि धनं लभेत् यं यमिच्छेत् मनसा तं लभति मानवः एवं स्तुतस्तदा देवैः महता गणनायकः अभिषिक्तस्य रुद्रस्य सोमस्यापच्यतां गतः
एतस्यां यस्तिलान् भुक्त्वा भक्त्या गणपतिं नृपा आराधयति तस्याशु तुष्यते नास्ति संशयः आराधयति तस्यासु तुष्यते नास्ति संशयः यश्चैतत्पठे स्तोत्रं यच्चैतच्छृणुयात् सदा न तस्य विघ्ना जायन्ते न पापं सर्वदा नृपा। ज्ञानशक्तिमुमां दृष्ट्वा यद्दृष्टं योम्निशम्भुना यच्चोक्तं ब्रह्मणा पूर्वं शरीरं तु शरीरिणां यच्चापि हसितं तेन देवेन परमेष्टिना एतत्कार्यचतुष्केण पृथिव्यां च चतुष्वपि प्रदीप्तास्यो महादीपः कुमारो भसयिन्दिशः परमेष्टिगुणैर्युक्ता साक्षात् रुद्रैवापरः उत्पन्नमात्रो देवानां योषितः सम्प्रमोहयन् कान्त्या दीप्त्या तथा मूर्त्या रूपेण च महात्मवान् तद्दृष्ट्वा परमं रूपं कुमारस्य महात्मनः उमानिमीशनेत्राभ्यां तमपश्यति भामिनी। श्रीपरमेश्वर उवाच विनायको विघ्नकरो गजास्यो गणेशनामा च भवस्य पुत्रः एते च सर्वे तव यान्तु भृत्या विनायकाः क्रूरदृशः प्रचण्डाः उच्छुष्मदानादिविवृद्धदेहः कार्येषु सिद्धं प्रतिपादयन्तः भवाञ्च देवेषु तथा मुख्येषु कार्येषु चान्येषु महानुभावात् अग्रेषु पूजां लभतेऽन्यथा च विनाशयिष्यस्य कार्यसिद्धिम् इत्येवमुक्त्वा परमेश्वरेण सुरैः समौ काञ्चन कुम्भसंस्तैः जलैस्तदा सावभिषिक्तगात्रो रराज राजेन्द्र विनायकानां दृष्ट्वा विषिच्यमानं तु देवास्तं गणनायकौ तुष्टुवुः प्रयताः सर्वे त्रिशूलस्त्रस्य सन्निधौ त्रिशूलास्त्रस्य सन्निधौ नमस्ते गजवक्त्राय नमस्ते गणनायक विनायक नमस्तेस्तु नमस्ते चण्डविक्रमा नमस्तेस्तु विघ्नकर्त्रे नमस्ते सर्पमेखला नमस्ते रुद्रवक्त्रोद्धा प्रलम्बजठराश्रिता सर्वदेव नमस्काराद विघ्नं कुरु सर्वदा विघ्नं कुरु सर्वदा। श्रीपार्वत्युवाच अपुत्रोऽपि लभते पुत्रा न धनोऽपि धनं लभेत् यं यमिच्छेत् मनसा तं लभति मानवः
एवं स्तुतस्तदा देवै महता गणनायकः अभिषिक्तस्य रुद्रस्य सोमस्यापच्यतां गतः एतस्यां यस्तिलान् भुक्त्वा भक्त्या गणपतिं नृपा आराधयति तस्याशु तुष्यते नास्ति संशयः आराधयति तस्यासु तुष्यते नास्ति संशयः यश्चैतत्पटे स्तोत्रं यच्चैतत्तृणुयात् सदा न तस्य विघ्ना जायन्ते न पापं सर्वदा नृपा इति पुत्रगणपतिस्तोत्रं सम्पूर्णम्।